ॐ नन्दिकेश्वरासनाय नमः। ॐ नन्दिकेश्वरमूर्तये नमः। बिभ्राणं परशुं मृगं करतलैरीशप्रणामाञ्जलिम् भस्मोद्धूलनपाण्डरं शशिकला गङ्गाकपर्दोज्ज्वलम् पर्यायत्रिपुरान्धकं प्रमथपश्रेष्ठं गणं दैवतम् ब्रह्मेन्द्राच्युतपूजिताङ्घ्रिकमलं श्रीनन्दिकेशं भजे। श्रीनन्दिकेश्वरं ध्यायामि, आवाहयामि। श्रीनन्दिकेश्वराय नमः। अर्घ्यं समर्पयामि। श्रीनन्दिकेश्वराय नमः। पाद्यं समर्पयामि। श्रीनन्दिकेश्वराय नमः। आचमनीयं समर्पयामि। श्रीनन्दिकेश्वराय नमः। स्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। श्रीनन्दिकेश्वराय नमः। वस्त्रयज्ञोपवीतं समर्पयामि। श्रीनन्दिकेश्वराय नमः। अक्षतान् समर्पयामि। श्रीनन्दिकेश्वराय नमः। गन्धं समर्पयामि। गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि। श्रीनन्दिकेश्वराय नमः। पुष्पमालां समर्पयामि। श्रीनन्दिकेश्वराय नमः। पुष्पैः पूजयामि। ॐ नन्दिकेशाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ शिवध्यानाय नमः। ॐ परायणाय नमः। ॐ तीक्ष्णशृङ्गाय नमः। ॐ वेदभागाय नमः। ॐ विरूपाय नमः। ॐ वृषभाय नमः। ॐ तुङ्गशैलाय नमः। ॐ देवदेवाय नमः। ॐ शिवप्रियाय नमः। ॐ विराजमानाय नमः। ॐ नटनाय नमः। ॐ अग्निरूपाय नमः। ॐ धनप्रियाय नमः। ॐ शितचामरधारिणे नमः। ॐ वेदाङ्गाय नमः। ॐ कनकप्रियाय नमः। ॐ कैलासवासिने नमः। ॐ देवाय नमः। ॐ स्थितपादाय नमः। ॐ स्तुतिप्रियाय नमः। ॐ श्वेतोपवीतिने नमः। ॐ नाट्यनन्दकाय नमः। ॐ किङ्किणीधराय नमः। ॐ मत्तशृङ्गिने नमः। ॐ हाटकेशाय नमः। ॐ हेमभूषणाय नमः। ॐ विष्णुरूपिणे नमः। ॐ पृथ्वीरूपिणे नमः। ॐ निधीशाय नमः। ॐ शिववाहनाय नमः। ॐ शूलप्रियाय नमः। ॐ चारुहासाय नमः। ॐ शृङ्गिने नमः। ॐ नवतृणप्रियाय नमः। ॐ वेदसाराय नमः। ॐ मन्त्रसाराय नमः। ॐ प्रत्यक्षाय नमः। ॐ करुणाकराय नमः। ॐ श्रीकराय नमः। ॐ ललामकलिकाय नमः। ॐ शिवयोगिने नमः। ॐ जलाधिपाय नमः। ॐ चारुरूपाय नमः। ॐ वृषेशाय नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ गन्धराय नमः। ॐ सोमभूषाय नमः। ॐ सुवक्त्राय नमः। ॐ कलिनाशनाय नमः। ॐ सुप्रकाशाय नमः। ॐ महावीर्याय नमः। ॐ हंसाय नमः। ॐ अग्निमयाय नमः। ॐ प्रभवे नमः। ॐ वरदाय नमः। ॐ रुद्ररूपाय नमः। ॐ मधुराय नमः। ॐ कामिकप्रियाय नमः। ॐ विशिष्टाय नमः। ॐ दिव्यरूपाय नमः। ॐ उज्ज्वलिने नमः। ॐ ज्वालनेत्राय नमः। ॐ संवर्धाय नमः। ॐ कालाय नमः। ॐ केशवाय नमः। ॐ सर्वदैवताय नमः। ॐ श्वेतवर्णाय नमः। ॐ शिवासीनाय नमः। ॐ चिन्मयाय नमः। ॐ शृङ्गपट्टाय नमः। ॐ श्वेतचामरभूषाय नमः। ॐ देवराजाय नमः। ॐ प्रभानन्दिने नमः। ॐ पण्डिताय नमः। ॐ परमेश्वराय नमः। ॐ निरूपाय नमः। ॐ विरागपराय नमः। ॐ छिन्नदैत्याय नमः। ॐ नासाशूत्रिणे नमः। ॐ अनन्तेशाय नमः। ॐ तिलतण्डुलभक्षणाय नमः। ॐ द्वारनन्दिने नमः। ॐ सरसाय नमः। ॐ विमलाय नमः। ॐ पट्टसूत्राय नमः। ॐ कालकण्ठाय नमः। ॐ शैलाधिने नमः। ॐ शिलातनसुनन्दनाय नमः। ॐ कारणाय नमः। ॐ स्तुतिभक्ताय नमः। ॐ वीरकण्ठाय नमः। ॐ दन्ताय नमः। ॐ विष्णुनन्दिने नमः। ॐ शिवज्वालाग्राहिणे नमः। ॐ भद्राय नमः। ॐ अनघाय नमः। ॐ वीराय नमः। ॐ ध्रुवाय नमः। ॐ धात्रे नमः। ॐ शाश्वताय नमः। ॐ प्रदोषप्रियाय नमः। ॐ कुण्डलकृते नमः। ॐ भीमाय नमः। ॐ शिववर्णस्वरूपाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ श्रीनन्दिकेश्वरस्वामिने नमः। नानाविध परिमल पत्रपुष्पाणि समर्पयामि। श्रीनन्दिकेश्वरस्वामिने नमः। धूपमाघ्रापयामि। धूपानन्तरम् आचमनीयं समर्पयामि। श्रीनन्दिकेश्वरस्वामिने नमः। दीपं दर्शयामि।